विश्वतस्वमूर्तियं भवायस्य सन्निधे ओम सुमेधोमो ब्रवीतन्तरविश्वानिधेहित अग्निः च विष्णुं भगवानस्य विष्णुभेदीः गौरी मायसलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् अधिप्रतिदेवता सहित चंद्रग्रहमावाहयामि स्थापयामि पूजयामि ओम अग्निरमूर्धा दिवः कगत्पदिः पृथिव्या अयम् अपागं रेतागं सुजिन्वति अधिप्रतिदेवता सहित हेश्वरग्रहमावाहयामि स्थापयामि पूजयामि ओम कयानश्चित्र आभुवतोति सदा वृद्धस्सखा कयाविचिष्ठया वृता अलिङ्गौ कृष्णिरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्त्सुवः नमो अस्तु सर्पेभ्यो ये च पृथिवी मनो ये अंतरिक्षे ये दिविदेभ्यः सर्पेभ्यो नमः अधिप्रतिदेवता सहित राहुगणमावाहयामि स्थापयामि पूजयामि ओम केतं गृह्णन्न केतवेपेशो मर्या अपेशसे समुषद्भिरदायुधाः सचित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चंद्रं रयिं पुरवीरं बृहन्तं चन्द्रचन्द्राग्निर्गुणदेवस्व ब्रह्मा देवानां पदवी कवीनां ऋषिविप्राणां महिषो मृगाणां श्येनो वृद्राणां वस्वतिर्वनानां सोमः पवित्रमध्ये तिरेभन्न अधिप्रतिदेवता सहिता केतुगणमावाहयामि स्थापयामि पूजयामि ओम प्रणो देवी सरस्वती वादेभिर्वाजनीपति धीमगाः वातिरदमधृतानि विश्वर्तेन मित्रा वरुणा सचेभिः विघ्नोपवीतं परमं पवित्रं प्रजापतेर्यत्सहतं पुरस्ताद् आयुष्यमग्रियं प्रथमञ्जुशुक्रं यज्ञोपवीतं बलमस्तु तेजः पीठस्थावायुमण्डपदेवताभ्यो नमः समर्पयामि यज्ञोपवीतं समर्पयामि गन्धद्वाराङ्गुराधर्यान्त्यपुष्टाङ्गरीहिणे ईश्वरीगुं सर्वभूतानान्तानिहोपक्वये श्रियं श्रीगन्धां धारयामि हरिद्राचूर्णं समर्पयामि कुङ्कुमविलेपनं समर्पयामि कस्तूरिकादिसुगन्धपरिमलप्रवाहद्रव्यान् समर्पयामि पूजार्थे पुष्पैः पूजयामि सूर्याय नमः चन्द्रमसे नमः अंगारकाय नमः बुधाय नमः बृहस्पतये नमः शुक्राय नमः शनैश्चराय नमः राहवे नमः केतवे नमः वाणीसहित ब्रह्मणे नमः महालक्ष्मीसहित विष्णवे नमः गौरीसहित रुद्राय नमः इंद्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः ऊर्ध्वपुरुषाय नमः पृथिव्यै नमः पीठस्थावायुमण्डपदेवताभ्यो नमः नानाविध कालोचित ऋतुकालोद्भव परिमलपत्र पुष्पाणि समर्पयामि वनस्पत्युर्भवे दिव्ये नानागन्धे सुसंगतम् आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यत धूपमाघ्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि साज्यं त्रिवृत्तसंयुक्तं मन्निना योजितं प्रियागृहाणमङ्गलं दीपं त्रैलोक्यं दिवराभवं भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहिमान्नर्गाद्घोरात् दीपज्योतिर्नमोऽस्तु ते पीठस्थावायुमण्डपदेवताभ्यो नमः साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं ददाति शर्करा खण्डखर्जूरादिक्षीरघृतानि च आहारं भक्ष्यभोज्यं च नैवेद्यं प्रतिगृह्यताम् सद्यकारणैवेद्यं प्राणाय नमः पानाय नमः व्यानाय नमः उदानाय नमः समानाय नमः ब्रह्मणे नमः वीरस्तावायुमण्डपदेवताभ्यो नमः यथाशक्तिसम्भवनैवेद्यं निवेदयामि
पूगे फलताम्बूलं समर्पयामि हिरण्यगर्भाय महासुवर्णपुष्पदक्षिणां समर्पयामि मङ्गलनीराजनदीपम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते वीरस्तावायुधमण्डपदेवताभ्यो नमः मङ्गलनीराजनं सन्दर्शयामि रक्षां धारयामि भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात् सुवर्णदिव्यवेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि आत्मनमस्कारान् समर्पयामि यस्य स्मृत्यादिनामोक्त्यादिषु पूजाक्रियादिषु न्यूनं सम्पूर्णता याति सद्योक्तेदमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं पीठस्थावायमण्डपदेवता यत्पूजितं मया देवदेव परिपूर्णं दुस्ते अनेन आदृता पीठस्थावायमण्डपदेवता यथा शक्तिसम्भवितं द्रव्यनियमाचारपूजनेन भगवान् सर्वात्घातं श्रीपीठस्थावायमण्डपदेवता दिव्यचरणारविन्दार्पणमस्तु यजमान्याः शुभ एकादशस्थानफलावाप्तिरस्तु दशभक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमानत्रिंशन्लोचनमालया स्फुरद्दशनदंष्ट्रासा भीमरूपा हि भूमिका रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रिया खड्गं बाणं गदां शूलं सिंहं चक्रं भुजण्डिकम् अर्घ्यं कार्मुकं शीर्षं निश्चोदं धृतनं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम् सर्वदेव शरीरेभ्यो यावद्भूतामितप्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्त्रमण्डला रक्तवन्ध्या रक्तपादा रक्तजङ्घोरुन्नता सुचित्रजघना चित्रमाल्याम्बरभूषणा चित्रानुलेपना कान्ति रूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ति दक्षिणाधिक्रमाद् नक्षमालादिकमलं बाणोऽसिक्कुलिशङ्कदा चक्रं त्रिशूलं परशुशङ्को घण्टाचपाशकः शक्तिर्दण्डश्चर्मदा रप्पानपात्रिङ्गमण्डलः अलङ्कृतभुजानीभिरायुधैः कमलासनां सर्वदेवमयीमीशा महालक्ष्मीमिमान् प्रपापूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरीदेहात् समुद्भूताया सत्त्वै गुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी तथौ चाष्टभुजा बाणां मूसले शूलचक्रभृत् शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिपा एषा सम्पूजिता शक्त्या सर्वज्ञत्वं प्रयच्छति वन्देऽहं मन्दधुनाभानिन्दीव्रतलेक्षां मन्दारजन्मन्दारवल्लीं मागधदेवता उषसि मागधमङ्गलगायनेर्जटिति जागृहिता गृहिता गृह्यति कृपार्धकटाक्षनिरीक्षणैर्जगदिदं जगदम्ब सुखी कुरु महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी गायत्री देवी महाध्यायामि ध्यानं समर्पयामि कनककलशोभमानशीर्षं जलधरजुम्पि समुल्लसत्पदाकं भगवति तव सन्निवासहेतोर्मणिमयमन्दिरमेतदर्पयामि गायत्री देव्यै महादिव्यमन्दिरं समर्पयामि कनकमेव तद्दिशोभमानं दिशि दिशि पूर्णसुवर्णकुम्भयुक्तं मयि कृपया सुसुमर्चनं गृहीतुं मणिमयमण्डपमध्ये हि वासः गायत्री देव्यै नमः रत्नमण्डपं समर्पयामि तपनीयमयी सतोलिका गमनीया मृदुलोत्तरक्षिता नवरत्नविभूषिता मया शिविकेयं जगदम्बिदेर्पिता गायत्री देव्यै नमः आन्दोलिकां समर्पयामि शङ्खचक्रगदाहस्ती सुवर्णाभि सुशोभने मम देवी वरं देहि सर्वसिद्धिप्रदायिनी सहस्रशीर्षावृतसहस्राक्षसहस्रपादसभोगं विश्वतो वृत्तार्थिष्ठध्याङ्गुलं हिरण्यवर्णां हरिणीं सुवर्णरघुस्त्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोर्मावः गायत्री देव्यै नमः आवाहनं समर्पयामि नानावरप्रदां देवीं समाराधन सुप्रदां पीताम्बरधरां देवीं सर्वक्षोभवर्जितां कनकमयविदग्धिस्थापिते तुलकाढ्ये विविधकुसुमकीर्णे कोटिबालार्कवर्णीं भगवति रमणीये रत्नसिंहासनेऽस्मिन् उपविशपदैत्वं हेमपीठेन ध्याय पुरुषे वेदकं सर्वं निर्भूतं यत् भव्यम् उदामृतस्येषा नः यदन्नेनाद्रोहति रामावहजातवेदो लक्ष्मीमनुपगामिनीं स्यामरण्यं विन्देयङ्गामश्चम्बुरुजानहं गायत्री देव्यै नमः रत्नसिंहासनं समर्पयामि मणिमौक्तिकनिर्मितं महान्तं कनकस्तम्भचतुष्टयेन युक्तं कमनीयतमं भवानुभ्यं नवमुल्लाभिमिदं समर्पयामि गायत्री देव्यै नमः वितानं समर्पयामि सप्तकाञ्चनसङ्काशां कमलां कमलालयां कन्यानिन्द्रादिपूज्यां तां जगदम्बां नमाम्यहं दूर्वया सरसिदान्वितविष्णुक्रान्तयाचरितं कुसुमाढ्यं पद्मयुग्मसदृशे पदयुग्मे पाद्यमेतदुररी गुरुमातः
एतावानस्य महिमातोऽध्याय विश्वपूरुषापादो श्रेष्ठभूतानि त्रिपादस्यामृतश्री अक्षपूर्धामध्यामस्त्रादप्रबोधिनीं श्रियं देवीपक्वये श्रीर्मादेवी सदा गायत्री देव्यै नमः पादारविन्दयोः पाद्यं समर्पयामि जगद्वन्द्यां महालक्ष्मीं प्रकृतिं विष्णुवल्लभां रत्नसिंहासनस्थां च वन्दितां परमेश्वरीं गन्धपुष्पयवसरिषवदूर्वासिन्वितं निलभुजाक्षतमिश्रं हेमपात्रनिहितं सह रत्नैरर्घ्यमेतदुररीकुरुमातः शिवादोद्भौदे पुरुषः पादोऽस्यः भवात्मः ततो विष्णुचक्रामतो शासनानशने अपि हंसोऽस्मिदामृण्यप्राकारामार्द्राञ्जलन्तीं दृप्तां दर्पयन्तीं पद्मे स्थितां रत्नवर्णान्तामिहोपक्वये श्रियं गायत्री देव्यै नमः हस्तयोः अर्घ्यं समर्पयामि विद्याधरां महादेवीं पद्माक्षीं लोकमातरं सर्वैश्वर्यप्रदां च मनदानेन पूजयेत् जलदद्युतिनाकरेण जातीफलचक्कोललवङ्गगन्धयुक्तैः अमलैरमूर्तैरिवातिशीतेन भगवत्या चमनं विधीयताम् अस्माद्विराडजायता विराधोऽध्यपूर्धाजातो अतिरक्षदा वत्साद्धूमतो गृह चन्द्रामृभासनिजगाद्विलम्बीधेन लोके देवनिष्ठामुदामुदामुत्तनैमिषणमुम्रत्य लक्ष्मीर्मेण सदाम्बामृणे गायत्री देव्यै नमः आचमनं समर्पयामि ముచ్చట్లు బంద్ చేయండి ముచ్చట్లు బంద్ చేయాలన్నారు పూజ మనసును వాడతలేదు ముచ్చట్లు బంద్ చేయండి పంచామృతాదంతరే మంత్రే వేదోక్తకైరపి మధ్యే మధ్యే పూజయామి మధుపర్కపురస్సరం నిహితంగనగస్య సంపుటే విహితం రత్నవిధానకైన తదిదం భవతి కరైర్పితం మధుపర్కం జనని ప్రగృహ్యత పీఠస్థాత్ కాక మధుపర్కం गायत्री देव्यै नमः मधुपर्कं समर्पयामि एतच्चम्बकदैलं विविधैः पुष्पैः मुहुर्वाचितं न्यस्तं रत्नमये सुवर्णचषके भृङ्गैर्भ्रमद्भिर्युतं सानन्दं सुरसुन्दरीभिरभितो हस्तैर्धृतं देमया केशेषु भ्रमरप्रभेषु सकलेष्वङ्गेषु चालिप्यते श्रीगायत्री देव्यै नमः अभ्यङ्गनं समर्पयामि मातः कुङ्कुमपङ्कनिर्मितमिदं देहेदवोद्वर्तनं भक्त्याहं कलयामहे मनसा सम्मिश्रितकेसरैः केशानामलकैर्विहोद्विमलैः कस्तूरिकाद्यं विदैः स्नानं तेन रत्नकुम्भनीतैः संवासितोष्णोदकैः श्रीगायत्री देव्यै नमः उद्वर्तनं समर्पयामि नदीनां चैव सर्वासां मया नीतं जलं शुभम् अनेन स्नापयाम्यम्बा मन्त्रैर्वारणसम्भवैः एलोशीलसुवासितैः सकुसुमैर्गङ्गातीर्थोदकैः माणिक्यामलमौक्तिकादिकयुतैः स्वच्छैः सुवर्णोदकैः मन्त्रान् वैदिकतान्त्रिकान् परिपठन् सानन्दमत्यादरात् स्नानन्ती परिकल्पयामि जननी स्नानं त्वमङ्गीकुरु यत्पुरुषेण विषा देवाय नमतं बुधावसन्तोऽस्यासीदाज्यं ग्रीष्मैर्मशर्धवे आदित्यवर्णेन भवतिदातो वनस्पतिस्तो वृक्षोदवीवः तस्य फलानुदानन्तु मायान्तरायाश्च वाक्या अलक्ष्मीः शुद्धोदकस्नानं ततः पञ्चामृतस्नानं दधिदुग्धकृतैः समाक्षिकैः सितया शर्करया समन्वितैः स्नपयामि तवाङ्गमादृतो जननि त्वां पुनरुष्णवारिभिः एषश्च मे भगश्च मे द्रविणं च मे चन्द्रा च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे सीतं च मे लयश्च मे ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुगं च मे शेनं च मे सूषा च मे सुदिनं च मे शंसमेतमलापकर्षणस्नानं समर्पयामि పంచామృతస్నానం నువ్వు ఇక్కడ రికార్డ్ అవుతుంది కదా అడ్డం వస్తున్నావు నాన్న పక్కకు అడ్డం అక్కడ పీట కింద ఉన్నాయి స్వామి ओम आप्यायस्व समेतुते विश्वदस्सोमवृष्णियं भवावादिस्य संगते इति क्षीरेण स्नपयामि ओम दुधिग्राह्नो दारुषं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्रण आयुगुं शितारिषद इति दधुना स्नपयामि ओम शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनात्वच्छित्रेण पवित्रेण वसो सूर्यस्य रश्मि सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवमृदः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमारुम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः इति मधुना स्नपयामि ओम स्वादुपवस्पदिव्याय जन्मने स्वादिरिन्द्राय सुभवेतु नाम्ने स्वादिर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमान्मदाभ्यः
इति शर्करेण स्नपयामि। या फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्वगुंहसः इति नारिकेल फलोदकेन स्नपयामि। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम्। अश्वपूर्वामृधमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुषता। तांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां। त्वां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां वां वृणे। आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। उपैतु मां देवसखः कीर्तिष्टमनिना सह दुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यर्नुद मे गृहात्। गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्गरेहिणीः ईश्वरेगुं सर्वभूतानां तामिहोपक्वये श्रियं। श्रीर्मे भदतु अलक्ष्मीर्मे नश्यतु मनसः काममाकूतिं वाचः सत्यमशीमहि। शूनागुं रूपमन्नस्य महिष्ये श्रयतां यशः कर्दमेन प्रजा भूतामिति सम्भव कर्दमा। श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तसिग्धानि चिक्लीतवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। आम् आवह जातवेदो लक्ष्मीमनपगामिनीः यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वानविन्देयं पुरुषानहम्। यश्रुतिः प्रयतो भूत्वा दुर्यादाज्यमन्वहम् श्रियः पञ्चदहर्चन्द्र श्रीकामः सततं जपेत्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। वस्त्रं समर्पयामि। सर्वसिद्धिप्रदां देवीं सर्वलोकमहेश्वरीं नानारत्नधरां वन्दे नानागुणविधायिनीं। तं यज्ञम्बरेः प्रोक्षन्न पुरुषञ्जानुकृतः तेन देवायन्ता साध्यार्थे शुद्धिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसबुद्धिं च सर्वाण्यर्नुद मे गृहात्। श्रीगायत्रीदेव्यै नमः। उपवीतम् उत्तरीयं समर्पयामि। नवरत्नयुते मयार्पिते कमनीये तपनीय पादुके सविलासमिदं पदद्वयं कृपया देवि तयोर्निधीयताम्। श्रीगायत्रीदेव्यै नमः। दिव्यपादुके समर्पयामि। बहुभिरगुरुधूपैः सादरं धूपयित्वा भगवति तव केशान् गङ्गदैर्मार्जयित्वा सुरभिभिरविन्दैश्चम्पकैश्चार्चयित्वा झटिति कनकसूत्रैर्जूटमन्वेष्टयामि। केशपाशबन्धनम् गायत्रीदेव्यै नमः। केशपाशबन्धनं समर्पयामि। सौवीराञ्जनमिदमम्ब चक्षुषोस्ते विन्यस्तं कनकशलाकया मया यत् तन्नूनं मलिनमपच्युदक्षसङ्गात् ब्रह्मेन्द्र्यादभिलषणीयतामियाय। श्रीगायत्रीदेव्यै नमः। नेत्रयोः सौवीराञ्जनं समर्पयामि। माणिक्यमुक्ताफलविद्रुमैश्च गारुत्मदैश्चान्यथपुष्यरागैः वज्रं च नीलं च गृहाण देवि गोमेधि वैढूर्यकृतांश्च हारान्
मंजीरे पदयोर्निधाय विचरो विन्यस्य काञ्चीं कटौ मुक्ताहार मुरोजयोरनुपां नक्षत्रमालाङ्गळे केयूराणि भुजेषु रत्नवले श्रेणीकरे शुक्रमान् काटङ्के तव कर्णयोर्विनिद्धे शीर्षे च चूडामणिम् धम्मिल्ले तवै देवी हेमकुसुमान्याधाय फालस्थले मुक्तारादिविराजेमतिलकं नासापुटे मौक्तिकं मातर्मौक्तिकजालिकान्तकुजयोः सर्वाङ्गलेषूर्मिकाः कट्याङ्काञ्चनकिङ्किणी विरिद्धते रत्नावतं संश्रुतौ ॐ हिरण्यरूपस्य हिरण्यसन्दृगपाण्डवात्सेद हिरण्यवर्णः हिरण्ययात्पर्योनेर्निषद्या हिरण्यदादत्यन्नमस्मै श्रीगायत्रीदेव्यै नमः सर्वाभरणानि समर्पयामि। चंदनागुरकर्पूर गोरोचनसुकुङ्कुमं कस्तूर्यादिसुगन्धाढ्यां सर्वाङ्गेषु विलेपये मातःपालतले दवादमिले काश्मीरकस्तूरिका कर्पूरावृभिः करोमिन्द्रिकं देहेङ्गरागन्धव वक्षोजादिषु यक्षकर्तमरसैः स्विग्गादपुष्टद्रवैः पादौ चन्दनलेपनादिभिरहं सम्पूजयामि क्रमात् तस्मात् जिज्ञात् सर्वतः संभृतं प्रसदाजम्बशोकस्ताचक्रे वयाभिज्ञान आरण्यान् ग्राम्याच्चे गन्धद्वारान्दुराधर्याञ्चविष्टाङ्गरेहिणे ईश्वरें सर्वभूतानां तामिहोपत्वये श्रियं श्री गायत्रीदेव्यै नमः श्रीगन्धं समर्पयामि। అమ్మవారి కాళ్ళ దగ్గర ఒక పువ్వుకు గంధం, ఒక పువ్వుకు పసుపు, ఒక పువ్వుకు కుంకుమ పెట్టి అక్కడ కాళ్ళ దగ్గర పెట్టండి. శ్వేతవర్ణానమలభాన్ కుంకుమాత్తాంశతండులాన్ అక్షతానర్పయిష్యామి లలాటఫలకే విదౌ रत्नाक्षतैस्त्वां परिपूजयामि मुक्ताफलैर्वा रुचिरैर्विद्धैः अखण्डितैर्देवीवादिभिर्वा काश्मीरमङ्गाङ्किततण्डुलैर्वा तस्मात् जिज्ञात् सर्वतः रजस्सामाजिग्रे छन्दाभिषेज्ञरे तस्मात् यजस्तस्मादजागिता श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु। श्री गायत्रीदेव्यै नमः। రెండు అక్షతలు వేయండి అమ్మవారి కాళ్ళ దగ్గర. రత్నాక్షతాన్ సమర్పయామి। हरस्यार्धशरीराङ्गे हंसरूपेदीश्वरे हस्तमुद्रां सिद्धरे हरिद्रां मातृगेऽर्पये अहिरवभोगे प्रिये देवाहं ध्याया हेजम्बरिवाधमानः सज्जना विश्वावैनान् विद्वान् पुमान् पुमानं सम्परिपाद विश्वतः। श्री गायत्रीदेव्यै नमः। हरिद्राचूर्णं समर्पयामि। कैलासवासिनी देवी कस्तूरी तिलकाधरे कौलिनी गिरिजादेवी कुङ्कुमान् मातृगेऽर्पये या गङ्गोरियासिनी वालया रागाया सरस्वती इन्द्राणी वद्भूतये वरुणानीं स्वस्तये सुमङ्गलेर्यं मधोरिमागं समेत पश्यदा सौभाग्यमस्ये तत्पायादास्त्वं विपरेतन। श्री गायत्रीदेव्यै नमः। कुङ्कुमविलेपनं समर्पयामि। जननि चम्पकतैलमिदं पुरो मृगमदोपयुतं पटवासकं सुरभिगन्धयुतं चतुर्भुजे सपदि सर्वमिदं प्रतिगृह्यताम् आयने देवरागिणे दुर्वारोहन्तु पुष्पिणीः सदाश्च पुण्डरीकाणि समुद्रस्य गृहा इमे। श्री गायत्रीदेव्यै नमः। सुगन्धपटवासादिकं समर्पयामि। सीमन्ते ते भगवति मया साधन्यस्तमेतत् सिन्दूरं मे हृदये कमले हर्षवर्षन्तनोतु बालादित्यद्युतिरिव सदा लोहितायस्य कान्ति स्वान्तध्वान्तं हरतु सकलं चेतसा चिन्तयामि। श्री गायत्रीदेव्यै नमः। सीमन्ते सिन्दूरं समर्पयामि। मंदार पारिजाताब्ज केतकी पाटली सुमैः मालती मल्लिका पुष्पैः सर्वपुष्पैश्च पूजये मंदार कुन्द करवीर कदम्ब पुष्पैः स्वां देव सन्ततमहं परिपूजयामि। जाती जपावकुल चंपक केतकादि नानाविधान् कुसुमान् अर्पयामि। मालती वकुल हेम पुष्पिका कांचनारु करवीर कैतकैः कर्णिकारगिरि कर्णिकादिभिः पूजयामि जगदम्बदेवं पारिजातशतपत्रपाटलैर्मल्लिका वकुल चंपकादिभिः अम्बुजैर्विकसितैश्च सादरं पूजयामि जगदम्बदेवं। तस्मादश्वादायन्दाय केतोभयात्तधागावो भजङ्गरे तस्मात् जातादावयः मनः काममागो जम्बातः सत्यमहीमहि वशूनां रोगमन्नस्य मयि श्री श्रीवामिदः। అమ్మవారి కాళ్ళ దగ్గర అక్షతలు వేస్తూ ఉండండి. మహాకాళ్యే నమః పాదో పూజయామి. వారాహ్యే నమః దంధే పూజయామి. జ్యోత్స్నాయ నమః జామినే పూజయామి. బ్రహ్మాణ్యే నమః ఊరు పూజయామి. బ్రాహ్మ్యే నమః గుహ్యం పూజయామి. ఖండమండలవాసిన్యే నమః గణిం పూజయామి. వైష్ణవ్యే నమః నాభిం పూజయామి. శివాయ నమః హృదయం పూజయామి. సుభద్రాయ నమః కంఠం పూజయామి. సర్వాస్త్రధారిణ్యే నమః బాహుం పూజయామి. మహాసరస్వత్యే నమః రావోయి నందబాల పరుగున రాగోపాల నిన్ను గావగ జాలమవేళ పరుగున రాగోపాల నన్ను గావగ జాలమి భవం భవాని సహితం నమామి। జగదంబ విశ్వపాలిని మాతా కీ జగదంబ మహారాజ్ఞీ కీ హర నమః పార్వతీపతయే హర హర మహాదేవ హర।
सरस्वती बाला त्रिपुरसुंदरी राजराजेश्वरी भुवनेश्वरी अंबिके चंडिके दुर्गे परमेश्वरी ललिता परा भट्टारिके सामवेद प्रिय सामवेद सेवा मवधारया हे हे श्रीमातः देवदेवोत्तमे देवता सार्वभौमे अखिलांडकोटि ब्रह्मांड नायिके महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुरसुंदरी राजराजेश्वरी भुवनेश्वरी अंबिके चंडिके दुर्गे परमेश्वरी ललिता परा भट्टारिके अथर्वण वेद प्रिय अथर्वण वेद सेवा मवधारया ओम ध्रुवं ध्रुवेण हविषा वयसों मयामसि यथा न इन्द्रक्येवतीर्विशस्सं मनसस्करद ओम स्वस्ति हे श्रीमातः देवदेवोत्तमे देवता सार्वभौमे अखिलांडकोटि ब्रह्मांड नायिके महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुरसुंदरी राजराजेश्वरी भुवनेश्वरी अंबिके चंडिके दुर्गे परमेश्वरी ललिता परा भट्टारिके रामायण प्रिये रामायण सेवा मवधारया सहि देवैरुदीर्णस्य रावणस्य वधार्थिभिः अर्थितो मानुषे लोके जिज्ञे विष्णुः सनातनः ओम स्वस्ति हे हे श्रीमातः देवदेवोत्तमे देवता सार्वभौमे श्रीमदखिलांडकोटि ब्रह्मांड नायिके महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुरसुंदरी राजराजेश्वरी भुवनेश्वरी अंबिके चंडिके दुर्गे परमेश्वरी ललिता परा भट्टारिके महाभारत प्रिये महाभारत सेवा मवधारया अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि ओम स्वस्ति हे हे श्रीमातः देवदेवोत्तमे देवता सार्वभौमे देवदखिलांडकोटि ब्रह्मांड नायिके महाकाली महालक्ष्मी महासरस्वती बाला त्रिपुरसुंदरी राजराजेश्वरी भुवनेश्वरी अंबिके चंडिके दुर्गे परमेश्वरी ललिता परा भट्टारिके भागवत प्रिये भागवत सेवा मवधारया धर्म प्रोंगित गौतमोत्र परयोर्मिर्मस्तराणां सुधां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परेरीश्वरः सद्यो हृद्यवरुधत्ये सकृतिभिः शुश्रूणि विस्तक्षणाद् ओम स्वस्ति जगदम्ब विश्वपालिनी माता की जय। आदवी साइड जरूर కొంచెం పక్కన ఇటు ఇటు ఇట్రా ఆద్వి ఇట్రా నా రెండు నయనాలు ఉయ్యాలగా నా గుండె నాదాలు నీ జోలగా నా రెండు నయనాలు ఉయ్యాలగా నా గుండె నాదాలు నీ జోలగా జోలాలి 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 జో జోలాలి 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 జో అలిగావు మా పైన చిరుకోపమా అలిగావు మా పైన చిరుకోపమా అది ఎంతసేపో నే చూడనా అది ఎంతసేపో నే చూడనా జోలాలి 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 జో జోలాలి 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 జో నా రెండు నయనాలు ఉయ్యాలగా నా గుండె నాదాలు నీ జోలగా గారాల మా స్వామిని దురించెరా గారా
ముత్యాల మా తల్లిని దురించగా మహారాజు మారాము చాలించరా మహారాజు మారాము చాలించరా జోలాలి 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 జో జోలాలి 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 జో భ్రమరాలు నిదురించు కమలాలలో భ్రమరాలు నిదురించు కమలాలలో సుమచాల పయనించి కిసలాలలో సుమచాల పయనించి కిసలాలలో జోలాలి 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 జో జోలాలి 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 జో నీ అమ్మ మీ నాన్నని దురించగా మీ అమ్మ మీ నాన్నని దురించగా ఇకనైన ఈ రేయి పవలించరా ఇకనైన ఈ రేయి పవలించరా జోలాలి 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 జో జోలాలి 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 జో ముక్కోటి దేవుళ్ళు దీవించగా ముక్కోటి దేవుళ్ళు దీవించగా ముత్యాల ఉయ్యాలలుగేయవా ముత్యాల ఉయ్యాలలుగేయవా జోలాలి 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 జో జోలాలి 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 జో నిలవంక విరబూసే ఆకాశమే నిలవంక విరబూసే ఆకాశమే నెలరాజు దిగి వచ్చె నీ కోసమే నెలరాజు దిగి వచ్చె నీ కోసమే జోలాలి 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 జో జోలాలి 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 జో నా రెండు నయనాలు ఉయ్యాలగా నా గుండె నాదాలు నీ జోలగా నా గుండె నాదాలు నీ జోలగా జోలాలి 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 జో జోలాలి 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 జో జోలాలి జో జోలాలి జో जो जो दयावाल जो सत्यशीला जो दयावाल जो सत्यशीला राजेश्वरी लील रम्मु मम्मेला जो दयावाल जो सत्यशीला जो जो लाली जो लाली जो लाली जो दयावाल जो सत्यशीला राजेश्वरी लील रम्मु मम्मेला जो दयावाल जो सत्यशीला दासुలను బ్రోవగా నీ సాటివారు దాసులను బ్రోవగా నీ సాటివారు బాస చేసెదనీరు వసుధలో లేరు బాస చేసెదనీరు వసుధలో లేరు జో జోలాలి జో జోలాలి జో దయావాల జో సత్యశీలా రాజేశ్వరీ లీల రమ్ము మమ్మేలా జో దయావాల జో సత్యశీలా మా తల్లి నీవే మా తండ్రి నీవే మా తల్లి నీవే
మా తండ్రి నీవే దాత నీవే మాకు దైవతము నీవే దాత నీవే మాకు దైవతము నీవే జో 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 జోలాలి జో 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 జోలాలి జో జో జోలాలి జో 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 దయావాల జో సత్యశీల రాజేశ్వరి లీల రమ్ము మమ్మేలా జో జో దయావాల జో సత్యశీల ద్రోసివేయగనాదు దోషమే మమ్మా ద్రోసివేయగనాదు దోషమే మమ్మా గాసి పెట్టక నన్ను కాపాడుకోమా గాసి పెట్టక నన్ను కాపాడుకోమా జో జో జోలాలి జో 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 జోలాలి జో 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 దయావాల జో సత్యశీల రాజేశ్వరి లీల రమ్ము మమ్మేలా జో జో ఏ గతిన్ బాలకుల నేలవలెనచు ఏ గతిన్ బాలకుల నేలవలెననుచు యోగ నిద్రంగనుము యోచించుకొనుచు యోగ నిద్రంగనుము యోచించుకొనుచు జో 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 జోలాలి జో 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 జోలాలి జో జో జోలాలి జో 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 దయావాల జో సత్యశీల జో జో దయావాల జో సత్యశీల రాజేశ్వరి మమ్ముర ఏదేనునైనా నీ దయామయ దృష్టి ఏదేనునైనా తాదరింపగసేయ తగునెట్టులైనా తాదరింపగసేయు తగునెట్టులైనా జో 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 జోలాలి జో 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 జోలాలి జో జో జోలాలి జో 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 దయావాల జో సత్యశీల జో జో దయావాల జో సత్యశీల జో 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 జోలాలి జో జో జోలాలి జో జో జోలాలి జో జో జోలాలి జో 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 జోలాలి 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 జో జో